छात्र काले भी छात्र से जीवनं भवति तत्रापि नेतृत्व रूपेण सर्वेषां कृते हितकारी स्वरूपं भवेत् एत अस्मात् कारणात् तत्रापि नेतृत्वं कृतं अस्मात् कारणात् राजकुमाराः सन्ति। पश्चात् तु महाविद्यालये विश्वविद्यालये भी अध्यक्ष रूपेण विराजमाना तत्रापि राजकुमाराः सन्ति। विधानसभायां यदि राजकुमारः राजते विराजते उद्घोषो भविष्यत्येव अस्मात् कारणात् तत्रापि राजकुमाराः सन्ति। यदा एते मंत्रिपदे विराजमानः आसन् तत्रापि आयुर्वेदस्य कृते तु राजकुमाराः एव आसन् अस्मात् कारणात् एते सर्वदा सर्वेभ्य पूजनीया सन्ति। अहं तु सर्वदा आशीर्वादं।